वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। गतकक्षायाम् अस्माभिः दृष्टं यत् नन्दिन्याः नाम माता या वर्तते कामधेनु सुरभिः सा दिलीपं शप्तवती यतो हि सा एवं चिन्तितवती अनेन मम अपराधः कृतः इति कृत्वा सा उक्तवती यावत् भवान् दिलीपः मम प्रसूतिं न पूजयिष्यति तावता कालेन भवान् पुत्रं न प्राप्स्यसि अथवा पुत्रीं न प्राप्स्यसि। एतावता शापः सुरभेः आसीत्। ततः वसिष्ठः एतत् सर्वं दिलीपं निवेदयति किं किं करणीयं, नन्दिन्याः सेवा कथं करणीया, एतत् सर्वम् अस्माभिः सेवायाः विधिः कथम् अस्ति तत्सर्वं निवेदयन् अस्ति। तस्मिन् विषये किञ्चित् अस्माभिः अधीतमेव पुनः दर्शयामि। नन्दिन्याः सेवा प्रकारः, सेवायाः विधिः कीदृशः वर्तते। दिलीपस्य कृते किञ्चित् उक्तं महर्षि वसिष्ठेन वन्यवृत्तिरिमां शश्वत् आत्मानुगमनेन गाम्। नाम प्रथमः विधिः कः, यू हैव टू फॉलो हर wherever she goes, you have to go along with that. And how you should live, vanyavrittihi san, whatever or however a people or sages live in vanam, they just eat kanda roots etc. In the similar way, even though you are a king, but you shall follow all these rules which belongs to ashrama, right? So वन्यवृत्तिः सन् व्रति सन् तत्र किम् इमाम् आत्मानुगमनेन इमां गाम् आत्मानुगमनेन प्रसादयितुम् अर्हसि। By following her you will be pleasing her. By your she will be pleased by your this attitude. If you follow her, she will bless you. Like what it is said, vidya abhyasanena eva prasadayitum arhate. In the similar way you will be pleasing her. So this shloka we had seen, and this is very well known or very quoted line, vidya abhyasanena eva. That much phrase is always quoted here and there. So we have seen this. Next, one more vidhi for Dilipa. Prasthitayam pratishthethaha sthitayam sthitimacharehe nishannayam nishidasyam pitambhasi piberapah iti. यदा सा प्रस्थिता भवति तदा भवान् अपि प्रतिष्ठेथाः एकम्। यदा सा स्थिता भवति, यदा सा तिष्ठति तदा भवान् अपि किं कुरु, स्थितिम् आचर, स्थगनं कुरु भवतः। तिष्ठ इति अर्थः। निषन्नायां निषीद, निषन्नायां नाम यदा सा उपविशति निषन्ना भवति तदा भवान् अपि किं कुरु, निषीद, भवान् अपि उपविशतु। अस्यां पीताम्बसी सत्यां यदा सा जलं पिबति तदा भवान् अपि अपः पिबेः, भवान् अपि जलं पिबेः। यावत् सा जलं न पिबति तावत् न पातव्यम् इति अर्थः। एतद् दृष्टमासीत्, टीका द्रष्टव्या आसीत्। अस्या नन्दिन्यां प्रस्थितायां सत्यां प्रतिष्ठेथाः। यदा सा प्रस्थिता भवति तदा भवान् अपि प्रयाहि इति अर्थः। सरलम् अस्ति। तत्र तिष्ठेथाः इति आत्मनेपदं रूपं दृश्यते, तस्य कृते कोऽपि नियमः वा? वस्तुतः अयं धातुः परस्मैपदिनः धातुः।
किन्तु आत्मनेपदिनः रूपाणि कथं चालयन्ति तस्य कृते सूत्रमस्ति सम समवप्रविभ्यस्तः यदा स्था धातु सम उपसर्गपूर्वक भवति अव उपसर्गपूर्वक भवति प्र उपसर्गपूर्वक अथवा वि उपसर्गको भवति तदा यद्यपि सः परस्मैपदिनः तथापि तस्य आत्मनेपदिनः रूपाणि भवन्ति। श्रूयते खलु अत्र वर्षा जायमाना वर्तते, सम्यक् श्रूयते खलु? अस्तु इति कृत्वा किं प्रतिष्ठेथाः इति आत्मनेपदिनः रूपमस्ति। स्थितायां स्थितिम् आचर यदा सा स्थिता भवति, स्थितायां नाम निवृत्तगतिकायां यदा सा तस्या गतिः निवृत्ता भवति तदा किं करणीयं? भवानपि स्थितिम् आचरे, भवानपि तिष्ठ इति अर्थः। निषन्नायाम् इत्यस्य अर्थः दीयते उपविष्टायां, तस्याम् उपविष्टायां सत्यां भवानपि उपविश इति। विद्यार्थी लोट्लकार उपविष्ट, अत्र उपविश इति लोट्लकार। पीताम्भसि नाम किं? पीतम् अम्बः यया सा पीताम्भा, तस्यां पीताम्भसि सत्याम् अपः पिबेः। सरलमस्ति। वेन् शी ड्रिङ्क्स् वाटर् यू शाल् ड्रिङ्क्। सति सप्तम्याः सम्यक् उपयोगः कृतः। अस्य गतकक्षायाम् अभ्यासः कृतः। नन्दिन्याः अथवा कामधेनोः सेवायाः विधिः कः तत्प्रकरणं जायमानं वर्तते। 89 तक देखा हमने। अभी आगे भी, अभी सुदक्षिणा के लिए क्या कहा जा रहा है, आप सुदक्षिणा जी ने क्या करना चाहिए उसके बारे में चिंतन है। वधुर्भक्तिमती चैनाम अर्चिताम आवतपोवनात् प्रयता प्रातरण्वेतु सायं प्रत्युद्व्रजेदपि। सुदक्षिणया किं कर्तव्यं तत् अत्र उच्यते। सुदक्षिणा कीदृशी वर्तते? वधूः, सा पुत्रस्नुषा वर्तते। कस्य पुत्रस्नुषा? वसिष्ठस्य, कुलगुरु वसिष्ठस्य पुत्रस्नुषा वधू वर्तते। इतोपि कीदृशी अस्ति सा? भक्तिमती, शी इज डिवोटेड। तथा कीदृशी अस्ति? प्रयता, यत इज टू कंट्रोल। प्रयताः, प्रयता अस्य अर्थः भवति वन हू कंट्रोल्स हर ओन सेंसेस एक्सेट्रा, मीन्स शी इज लाइक अ मुनि ओनली हू सुदक्षिणा प्रयता अस्ति सा। अर्चिताम एनाम आफ्टर वर्शिपिंग हर मीन्स काउ, आफ्टर वर्शिपिंग द काउ प्रातः आतपोवनात् अन्वेतु। नाम किम? आतपोवनात् इत्यस्य आ इत्यस्य अर्थद्वयं मया पूर्वमेव उक्तम। मर्यादा अभिविधि, से लेकर के पर्यंत, ऐसे दो अर्थ है। पहला अर्थ है से लेकर, दूसरा अर्थ है पर्यंत। तो यहाँ पर्यंत ऐसा अर्थ हम ले रहे। आतपोवनात् नाम तपोवन पर्यंतम, अन्वेतु नाम अनुगच्छतु। यदा सा प्रस्थिता भवति का धेनुः तदा सुदक्षिणा ताम अन्वेतुः अनुगच्छतुः। कियद्दूरम् अन्वेतुः? तपोवनात्। तत्र बाउंड्री वर्तते खलु आश्रमस्य। टिल दैट बाउंड्री शी शुड, सुदक्षिणा शुड फॉलो हर दैट काउ। Thereafter Dilipa will take care. She cannot go with Dilipa in forest. She only can go till boundary of that ashrama, tapovana. Okay, tapovanat anvetuhu. Then what? Thereafter, when she comes back, that cow comes back at evening, sayam api pratyudvrajet. प्रत्युत्व्रजत इत्यस्य अर्थः भवति यदि कोऽपि अतिथिः अस्माकं गृहे आगच्छति तत्र अयं विधिः वर्तते। विधिः कः? यः गृह स्वामी वर्तते तेन स्व आसनं त्यक्त्वा तस्य स्वागतार्थं गन्तव्यम् अतिथीनां। सः ज्येष्ठः भवेत् वा कनिष्ठः भवेत्। यदि अतिथिः अस्ति स्व आसनं त्यक्त्वा गन्तव्यम् एव, यस्मात् सः देवः वद् भाति। अतिथिः प्रविशति गृहान् इति कठोपनिषदि वर्तते खलु। यदि अतिथेः सम्यक् स्वागतं न क्रियते चेत् सः सर्वं त्यक्त्वा गच्छति, सर्वं स्वीकृत्य गच्छति इति अर्थः।
जलन सः दहन एव प्रविशति इति तत्र प्रयोगः दृश्यते इति कृत्वा अतिथेः स्वागतम् आवश्यकम्. So there are two vidhis are explained to Sudakshinaji, that when she when she goes at morning, you should follow her till Tapovana, that boundary, and when she comes back at evening, you should go and visit her and welcome her. So that these are two vidhis. वधूः जाया इति तत्र उक्तं. जाया पत्नी, तस्य पत्नी दिलीपस्य. वधूः कस्य? वसिष्ठस्य. भक्तिमती, सा भक्तिमती अस्ति यथा भक्तिमान् भक्तिमती. प्रयता, यतेन्द्रिया सा वर्तते. जितेन्द्रिया सा वर्तते. सती, एवं सती गन्धादिभ्यः इति स्यात्. तत्र गन्वादिभ्यः इति दृश्यते, किन्तु गन्धादिभिः अर्चिताम् एनां गां प्रातः आतपोवनात् अन्वेतुः. आतपोवनात् आङ् अत्र मर्यादा अर्थे उपयुक्तः. मर्यादानां पर्यन्तं, मर्यादा इत्यस्य अर्थः भवति पर्यन्तम् इति. तत्र आ प्लस् तपोवनात् भिन्नं भिन्नं दृश्यते. पदद्वयं च एतत्. कस्मात्? आ इत्यस्य कः कर्म प्रवचनीय संज्ञा अस्ति खलु इति कृत्वा भिन्नः आ इति भिन्नं पदं वर्तते. अन्वेतुः नाम किम्? अनुगच्छतुः, फॉलो, शी शुड फॉलो. सायमपि प्रत्युत्व्रजेत्. प्रत्युत्व्रजेत् नाम किम्? प्रत्युद्गच्छेत्. स्व आसनं त्यक्त्वा, स्वस्थानं त्यक्त्वा तस्याः स्वागतार्थं, धेन्वोः स्वागतार्थं सुदक्षिणा तत्र गच्छेत्. प्रत्युद्गच्छेत् इति अर्थः. सरलमस्ति, अग्रे गच्छामि, बहु समापनीयम् अस्ति. इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव, अविघ्नमस्तु ते स्थेयाः पितेव धूरिपुत्रिणाम्. अयं श्लोकः अपि बहुवारं कोट् कृतः. पितेव धूरिपुत्रिणां भव नाम किम् उच्यते? अधुना आशीर्वादं प्रददाति महान् महर्षि वसिष्ठः. इति आप्रसादात् नाम यदा सा प्रसन्ना भविष्यति, तस्याः प्रसादेन अस्याः अन्वयं दर्शयामि. इति त्वम् इति नाम एतावता यथा कथितं, दिलीपेन किं कर्तव्यं? यदा सा पीतजला भवति तदा भवानपि जलं पिब, यदा सा तिष्ठति तदा भवान् तिष्ठ, एतादिकं दिलीपस्य कृते उक्तं. सुदक्षिणायाः कृते किम् उक्तं? भवती अपि तस्याः पूजनं कृत्वा प्रातःकाले तां गाम् अन्वेतुः, सायङ्काले प्रत्युद्गच्छेयुः इति उक्तम्. अधुना इति शब्देन तत्सर्वं ज्ञातव्यं. त्वम् आप्रसादात्, प्रसादानन्तरम् अस्याः कामधेनोः नन्दिन्याः प्रसादात् परिचर्यापरो भव. टिल नाम आप्रसादात्, टिल she becomes pleased with your seva, till that you have to do परिचर्या परः, सेवा एव परः यस्य कृते तादृशः भवान् भव. अर्थः अवगतः भवतु. Now you should serve her until she becomes pleased. That is the main sentence here. इति त्वम् आप्रसादात्, तस्याः प्रसादपर्यन्तं त्वं परिचर्यापरो भव इति अर्थः. भवान् भवतु, परिचर्यापरः भवतु, सेवकः भवतु. Then he blesses him. ते अविघ्नम् अस्तु, तव अविघ्नम् अस्तु. सर्वाणि कार्याणि अपि साधयितुं तत्र ब्लेसिंग्स् आवश्यकं भवति खलु इति कृत्वा he says there may not be any obstruction, no vignam, obstacles. Avignam, no obstacle overcome you. Pitev putrinam dhuristeya means what? Pitev yatha bhavatah pita bhavan prapya
यथा धूरिं स्थितः वर्तते नाम श्रेष्ठः सः स्वकीयं अथवा स्वं धूरिः श्रेष्ठः गणयति तथैव भवान् अपि तादृशं भवादृशं पुत्रं प्राप्य भवान् अपि पुत्रीणां मध्ये धूरिं स्थेयाः। मतलब क्या कि जैसे आपको पाकर के आपके पिता श्रेष्ठता का अनुभव करते हैं, मतलब अपने आप को खुद को श्रेष्ठ मानते क्योंकि हमने ऐसा पुत्र पैदा किया है ना, हमारा ऐसा पुत्र है, वैसे ही आपको भी ऐसा पुत्र हो जाए और उन पुत्रों के कारण आप भी सारे श्रेष्ठ पिताओं में उस धूरिता को प्राप्त करें, उस श्रेष्ठता को प्राप्त करें। सो इट इज एक्सप्लेन, मे यू स्टैंड लाइक योर फादर at the head of those who are blessed with worthy son. So this is the meaning of piteva putrinam dhuristreya इति नाम अनेन प्रकारेण गत प्रकारेण गत श्लोकेषु दृष्टमेव। त्वम् आप्रसादात् नाम किं प्रसाद पर्यन्तं, पुनः मर्यादा इत्यस्मिन् अर्थे आ इत्यस्य प्रयोगः। आंग मर्यादा अभिविद्योः अत्र मर्यादा इत्यस्य अर्थः स्वीकर्तव्यः। अस्याः धेनोः परिचर्यापरः नाम किं शुश्रूषापरः भव। ते नाम तव अविघ्नं विघ्नस्य अभावः भवतु, अविघ्नं भवतु, अविघ्नम् अस्तु। तत्र अव्ययभाव समासः समास प्रकरणे पठिष्यते अस्माभिः। पितेव पुत्रीणां नाम किं, पुत्रीणाम् इत्यस्य अर्थः भवति सत्पुत्रवतां, सज्जनः पुत्रः यस्य सः सत्पुत्रः। प्रशंसायाम् इणि प्रत्ययः उपयुज्यते, पुत्रीणि पुत्रीणाम् इति रूपं साध्यते। धूरिः नाम अग्रे स्थेयाः तिष्ठे, अग्रे भवान् अपि पितेव पुत्रीणां स्थेयाः तिष्ठेः इति अर्थः। आशीर्लिङ् लकार प्रयुक्तः आशीर्वादार्थे। अस्य तात्पर्यं किं श्लोकस्य, त्वत्सदृशः भवत्पुत्रः अस्तु इति भावः। यथा तव आचरणम् अस्ति तव पुत्रस्य अपि तथैव आचरणं भवेत्, त्वत्सदृशः आचरणं भवेत् इति तात्पर्यार्थः वर्तते। अग्रे अधुना दिलीपस्यापि आश्रमे वासव्यवस्था इत्यादिकं क्रियते। तथेति प्रतिजग्राह प्रतिमान् सपरिग्रहः आदेशं देशकालज्ञः शिष्यशासितुराणतः। दिलीपस्य कृते विशेषणानि वर्तन्ते। देशकालज्ञः, वन हू नो देश एंड काल। देशकाल हियर कैन बी टेकन एज you know in simple way we explain desha as a place etc, but here in this shloka desha is taken, agnehe sannidhi is called desha। अग्निहोत्रादिकं यदा क्रियते तत्र अग्निसन्निधि या भवति खलु, अग्निहोत्रादिकस्य कालम् अथवा सन्ध्याः कालं, तत्र अर्थः स्वीकर्तव्यः। कालः इत्यस्य कः अर्थः, अग्निसमाप्ति, अग्निहोत्रस्य समाप्ति या भवति तत्कालविशेष। देश नाम अग्नेः सन्निधिः, कालः इत्यस्य अर्थः भवति अग्निहोत्रस्य समाप्ति, अग्नियागस्य समाप्तिः। तदेव पूर्वम् अस्माभिः यदा दिलीपः आश्रमं प्रति गच्छति तदा अस्माभिः दृष्टमेव। सः पश्यति, प्रथमतः दृश्यते खलु इदं सर्वं। यदा सः आश्रमं गच्छति तदा वसिष्ठः किं कुर्वन् भवति, सायंकालीन संध्या कुर्वन् भवति। तदा सः जानाति तत्र गन्तव्यम् उत न, सः न गच्छति साक्षात्, यतोहि डिस्टर्ब भवति इति कृत्वा सः तिष्ठति। यदा सः यज्ञं समापयति वसिष्ठः तदा राजा दिलीपः तत्र गच्छति, तं मिलति। नाम किं, सः देशमपि जानाति, सः कालमपि जानाति, कदा कुत्र गन्तव्यं, कुत्र स्थातव्यम् इति सर्वं सः जानाति। ततः किं वर्तते, सः प्रीतिमान्, सः प्रसन्नः अस्ति, प्रीतिमान् अस्ति, सर्वेभ्यः सः रोचते राजारूपेण। शिष्यः, सः शिष्यः अपि अस्ति। कस्य शिष्यः, वसिष्ठस्य शिष्यः। कीदृशः शिष्यः, प्रियमान् शिष्यः, प्रियमान् इति तस्य विशेषणं कर्तुं शक्यम्। इतोपि कीदृशः अस्ति सः,
सपरिग्रहः, परिग्रह इत्यस्य पत्नी इति अर्थः भवति। सः पत्नीवान् अस्ति इति अर्थः। सपरिग्रहः सभार्यः इति अर्थः। आनतः नम्रः वर्तते, सः नमस्कारमपि करोति, नतः वर्तते इति अर्थः। शासितुः आदेशं तथेहि प्रतिजग्राह, यथा भवता आदेशः प्रदत्तः तथैव अहं करोमि, करिष्यामि, आई विल डू दैट, आई विल डू सो, तथा सः प्रतिजग्राह, एवं सः उक्तवान्। So discipline Shishya, disciple, he is a disciple of that sage who knew the proper place and time, being accepted in a pleased mood, Pritiman, with his queen, the command of his spiritual instructor, saying, I will do so. Okay. तथैव मल्लिनाथस्य देशकालज्ञः, देशः अग्निसन्निधि, पश्यन्तु, अग्निसन्निधिः, कालः अग्निहोत्र अवसान नाम अंतसमयः इति अर्थः। विशिष्ट देश काल लोपात् अमार्षे ज्ञातव्यः अव्याहतम् इति जानन्, कस्मिन् काले किं कर्तव्यम् अथवा किं तस्य लोप इत्यादिकं भविष्यति तत् स जानन् आसीत्, स जानाति स्म। अतः एव प्रीतिमान शिष्यः, दैट्स व्हाई ही वाज अ प्रीतिमान शिष्य। शिष्यः अंतेवासी, वन हु स्टेज इन आश्रम इज कॉल्ड अंतेवासी, सो ही वाज नाउ अंतेवासी। राजा सपरिग्रहः सपत्नीकः, पत्नी परिजनादान मूल शापा परिग्रहाः, शब्दाः वर्तन्ते परिग्रह इत्यस्य कृते, पत्नी इति एकः अर्थः, परिजनः बन्धुजनः इति अर्थः इत्यादिकम्। आनतः विनय नम्रः इति अर्थः। एवं सन् शासितुः नाम गुरोः आदेशं नाम आज्ञां तथेति, आई विल डू सो, प्रतिजग्राह, स्वीचकार, स्वीकृतवान् इति अर्थः। सरलमस्ति, अग्रे गच्छामि। अथ प्रदोषे दोषज्ञः संवेशाय विशाम्पतिं सूनुः सुनृतवाक् स्रष्टुः विससर्जोर्जित श्रियम्। अत्र अनुप्रास अलंकार भासते। प्रदोषे दोषज्ञः संवेशाय विशाम्पतिं सूनुः सुनृत विससर्ज ऊर्जित, तत्र पदानां सादृश्यता वर्तते। अथ प्रदोषे दोषज्ञः, तस्य अन्वयं पश्यामः कीदृशं वर्तते। अथ दोषे प्रदोषे सति, प्रदोषे, अथ प्रदोषे, प्रदोषे नाम सायं समयः अथवा सायंकालः, रात्रिकालः। दोषज्ञः, वन हु नोज दोषः, वन हु नोज सायंकालः, बोथ वी कैन टेक। दोष, जो दोष है उनको जानने वाले, दोषज्ञ का दूसरा भी अर्थ कर सकते हैं, जो अभी सायंकाल हो चुकी है ऐसा जानने वाले। तथैव कीदृशः वर्तते, सुनृकवाक्। इतोपि कीदृशः अस्ति सः, स्रष्टुः सूनु नाम पुत्रः। कस्य वर्णनम् अस्ति अत्र, वसिष्ठस्य। वसिष्ठः कीदृशः अस्ति, दोषज्ञः अस्ति। दोषज्ञः कस्मात्, सः दोषं जानाति। कस्य दोषं जानाति, दिलीपस्य। दिलीपेन कः दोषः कृतः आसीत्, यदा स्वर्गात् सः प्रत्यागच्छन् आसीत् गृहं प्रति, अयोध्यां प्रति, तदा तत्कृतदोषं वसिष्ठः जानाति। प्रदक्षिणा न कृता इति दोषः अस्ति, तद्दोषं सः जानाति इति कृत्वा दोषज्ञ इति कर्तुं शक्यते। सुनृकवाक्, सुनृतवाक्, सः सम्यक् वदति, साधुवाचा वदति। स्रष्टुः सूनुः वर्तते, सः ही इज अ सन ऑफ ब्रह्मा। किम् उक्तवान्, सः विससर्ज, विससर्ज नाम प्रेषितवान्। कं प्रेषितवान्, दिलीपाय प्रेषितवान् खलु, दिलीपं प्रेषितवान्। कीदृशं दिलीपं प्रेषितवान्, ऊर्जितश्रियम्। ऊर्जित नाम उदितश्रियं, यस्य कृते बहुश्रियं वर्तते, वेल्थ, बिकॉज ही वाज अ किंग। विशाम्पतिं दिलीपं, विशाम्पतिं नाम किं, मनुजस्य ईश्वरः। मनुजस्य कृते शब्दः वर्तते विष, विट् इति शब्दविशेषः भवति। विशाम् इति, विशाम्पतिः इति मनुषेश्वरः
मनुजेश्वरः नाम किं नृवरः इति अर्थः, नृपतिः अस्य अर्थः। विशाम्पति नाम नृपतिः। पश्यन्तु नूतनः शब्दः दृश्यते। पतिः किंग और स्वामी, केशां स्वामी नृणां स्वामी नृपतिः, विशां स्वामी विशाम्पतिः इति अर्थः। दिलीपं सः विससर्ज, कस्मै विससर्ज? फॉर व्हाट? संवेशाय। संवेश इत्यस्य अर्थः भवति निद्रा, शयनस्य कृते विससर्ज। So he understood, oh, this is the night time, so you please go to bed. That's how Bhagwan Vasishtha said to Raja Dilip. Okay, so this is simple. We'll move further. अथ प्रदोषे, प्रदोषे रात्रि समये, रात्रौ इति अर्थः। दोषज्ञः नाम किं? यः दोषं जानाति सः विद्वान्। अत्र कः दोषं जानाति इत्यादिकं समर्थव्यं। जो दोष को जानता है उसको विद्वान बोलते हैं, ऐसे उन्होंने किया है। लेकिन कौन से दोष को जानना है, या जो हमेशा दोष ही देखता है उसको विद्वान बोलना है क्या? नहीं, तो कॉन्टेक्स्ट देख के हमें लेना पड़ेगा। दोषज्ञः नाम विद्वान, विपश्चित दोषज्ञः इति अमरः। विद्वान के लिए विपश्चित अथवा दोषज्ञः इति शब्दः प्रयुज्यते। सुनृतवाक् नाम किं? यः सत्यं वदति, यः प्रियं च वदति, सः सत्यवाक् अथवा प्रियवाक्। अत्र तु सत्यप्रियवाक्। अयं कीदृशः वर्तते? महर्षिः सत्यप्रियवाक् वर्तते। प्रियं सत्यं च सुनृतं। सुनृतम् इत्यस्य अर्थः कः? प्रियं च सत्यं च सुनृतम् इति अर्थः भवति इति हलायुधः। स्रष्टुः सूनुः नाम किं? ब्रह्मपुत्रः, ब्रह्मदेवस्य पुत्रः मुनिः वसिष्ठः। अनेन प्रकृतकार्यनिर्वाहकत्वं सूचयति। कार्यनिर्वाहनार्थं भवान् विश्रान्तिं करोतु। कम् उक्तवान्? ब्रह्मपुत्रः मुनिः इति उक्तत्वात् प्रकृतकार्यनिर्वाहकत्वं सूचयति। नाम अधुना सः ब्रह्मपुत्रः अस्ति इति कृत्वा सः सर्वाणि कार्याणि अपि साधयिष्यति इति अर्थः। उदितश्रियम् इति दिलीपस्य विशेषणं, विशाम्पतिम् इति अपि दिलीपस्य विशेषणम्। अर्थः भवति मनुजेश्वरम्। द्वौ विशौ वैश्यमनुजौ इति उच्यते। विशौ इत्यस्य अर्थः भवति वैश्य अथवा मनुजः, अर्थद्वयम्। संवेशाय निद्रायै, स्यान् निद्राशयनं स्वापः स्वप्नः संवेश इति अमरः। नाम अत्र rather than using संवेश we can use संवेशाय, स्वापाय, निद्रायै, संवेशाय, स्वापाय इत्यपि प्रयोगः कर्तुं शक्यते। विससर्ज नाम किम्? आज्ञापयामास, आज्ञां दत्तवान्। सः he ordered him to go to bed, that is to retire to the bed. Okay, सरलमस्ति। अग्रे गच्छामि। सत्यामपि तपस्सिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास वन्यामेवास्य संविधां। साधुश्लोकः। अधुना कल्पवित् अस्ति कः? वसिष्ठः। सः स्वस्य स्वशक्त्या प्रतिस्वर्गमपि रचयितुं पारयिष्यति, तादृशं सामर्थ्यं अस्ति तस्य। किन्तु दिलीपस्य कृते किमपि कृतं वा तेन? दिलीपस्य कृते यद्यपि दिलीपः राजा, किन्तु अधुना व्रताचरणं कर्तव्यम् इति कृत्वा संविधां कल्पयामास। he just gave that शयनं, शयनार्थं किञ्चित् कूशग्रास इत्यादिकं दत्तवान्, तल्पा इत्यादिकं न निर्मितवान् इति अर्थः। कस्मात् कारणम् उच्यते? कल्पवित् मुनिः, महर्षि कल्पवित्, कल्पं जानाति इति कल्पवित्। अथवा कल्पस्य अर्थः षडांगेषु अपि एकं कल्प इति वर्तते खलु। व्याकरणं, कल्प, छन्दस्, निरुक्तम् इत्यादिकं तं जानाति इति कल्पवित्। अर्थद्वयं कर्तुं शक्यते। अथवा कल्पं जानाति इति कल्पवित्। कः? मुनिः। तपस्सिद्धौ, सत्यां तपः सिद्धिः भवेत्, तपसः सिद्धिः भवेत्। तत्सिद्धौ सत्यां, तत् सिद्धि होने के लिए नियमापेक्षया, नियमस्य अपेक्षया, तपसिद्ध्यर्थं
तत्र किम् आवश्यकं भवति, नियमाः आवश्यकाः भवन्ति, व्रतादिकम् आवश्यकं भवति। तस्य अपेक्षया अस्य वन्यां संविधां कल्पयामास। So whatever is required for getting that result, so that's how he gave him just kushashayya, not like bed etc. He gave a bed, but वन्य संविधा, भूमि पे उनको बैठाया या भूमि पे उनकी शैया वगैरह उन्होंने रची। यद्यपि वो कल्पवित है, सामर्थ्य बहुत है उनके पास। कल्पयामास का अर्थ होता है क्लृप्ति संपद्यमाने, वन हु कैन डू एनीथिंग, but still he had given bhojanadikam for Vishwamitra's sena, but here he doesn't give or allow anything for Dilipa. Why? Because he is performing vrata, that's why. Kalpavit vrata prayoga abhidnyah, one who knows vrata prayoga etc etc. Saha munihi tapasiddhau satyamapi tapasa eva. Okay, अत्र तपसिद्धौ सत्यमपि नाम किम, यद्यपि he is a tapasvi, one who has siddhis etc. Even though he has all kinds of siddhis, but he didn't give him siddhi nirmita bed etc. Tapasa eva raja yogya ahara sampadana samarthe api. Even though he has that samarthya to give raja yogya samarthya, raja yogya ahara, raja yogya shayya, for Raja, whatever is required, he can give, but he is not giving. Why? Niyamapekshaya. Vratacharya apekshaya. Vratacharya asti iti krutva. Asya राज्ञस्य कृते वन्याम एव यथा वनमध्ये यथा आवश्यकी भवति तथा संविधीयते अनेन इति संविधां कुशादिशयन सामग्रीम् इति अर्थः क्रियते। संविधां नाम वन्यां संविधां नाम कुशादिशयन सामग्रीं कल्पयामास संपादयामास, he gave. That is the meaning of this shloka. Now last shloka. निर्दिष्टां कुलपतिना सपर्णशालाम् अध्यास्य प्रयत परिग्रह द्वितीयः तच्छिष्याध्ययन निवेदितावसानां संविष्टकुशशयने निशां निनाय। सः अधुना तत्र परिवर्तनम् अस्ति, श्लोके परिवर्तनं। पूर्वस्मिन् काले तत्र श्रव्य काव्यमिति श्रव्यम् आसीत्, श्रव्यं च दृश्यं च, अत्र तु श्रव्य काव्यम् अस्ति। महाकाव्यम् इति श्रव्य काव्यम् इति कृत्वा श्रूयते स्म, तत् स्टेज परफॉर्मेंस not used to be there. So when they used to finish a sarga, that time there is a rule to change the meter. So here until this we used to see Anushtup Chanda. In last shloka, now this is Praharshini Chanda, to indicate that we are ending the first sarga. So that is the Maharshi Kim Praharshini Chande idam वृत्तम् अस्ति। सः नाम राजा दिलीपः कुलपतीनां निर्दिष्टां पर्णशालाम् अध्यास्य। He entered, he got that parnashala which was pointed by Kulapati. Now what is Kulapati? That is also interesting. I will, if time provides, if time allows me, I will explain Kulapati also. Nirdishtam Parnashalam Adhyasya, which was pointed by Kulguru Vasishtha, he entered into that Parnashala. Prayata Parigraha Dvitiyaha, this is the adjective of Dilipa. Which kind of Dilipa? Who is along with his wife. Then what he did? Kushashaye samvishtaha. He has entered into Kushashaya. And then what he did? Tat shishya adhyayana nivedita avasanam nisham ninaya. Very interesting. Now he went to the bed and then he come to know when he took a rest etc. And lastly he understood that, oh, I have passed that sandhya. That is the meaning. How he passed? Uchyate tat shishya Vasishtha Kulguru Vasisthasya shishya taihi शिष्यैः अध्ययनं क्रियते स्म, वेदाध्ययनम् इत्यादिकं।
कदा क्रियते स्म? प्रातःकाले ब्राह्ममुहूर्ते, यदा राजा शयनं प्रति गतवान्, सायं समयः आसीत्, रात्रिकालः आसीत्, सः शयनं कृतवान्, अधुना उत्थातव्यं। कदा उत्थितवान् सः? यदा शिष्याणाम् अध्ययनम् आरब्धं, तेन अध्ययनेन निवेदित अवसान। अध्ययनं किं निवेदितम्? ओ रात्र हैज गॉन, निशायाः अवसानम निवेदितम केन अध्ययनेन। मतलब क्या? जब वशिष्ठ जी के जो शिष्य थे, उन्होंने जब वेदाध्ययन जो पारायण जो आरंभ किया, उससे क्या निवेदित हुआ या उससे क्या बोधित हुआ कि अभी रात्र का अवसान हो गया है, रात्र समाप्त हो चुकी है, और ऐसी रात्र उन्होंने पास की, ऐसा वर्णन है। तो एक निमिष में कुछ समाप्त करूंगा मैं। सह राजा कुलपतिना नाम, कुलपति कह कुलगुरु वशिष्ठ, तेन मुनिकुलेश्वरेण, यह मुनिः तस्य राज्ञः कुलस्य ईश्वरः आसीत्, तेन मुनिकुलेश्वरेण वशिष्ठेन निर्दिष्टां दर्शितां पर्णशालाम् अध्यास्य, नाम किम्? अधिष्ठाय तत्र गत्वा तत्र उपविश्य इति, तस्याम् अधिष्ठानं कृत्वा तत्र गत्वा तत्र स्थित्वा इति अर्थः। अत्र तु पर्णशालायाम् इति भवेत् खलु इति प्रश्नश्चेत् न, अधिशिंस्थासां कर्म अधि उपसर्गपूर्वकं तिष्ठति धातोः इदं रूपम् अथवा आस् धातोः इति रूपम् इति कृत्वा कर्मत्वम् एव भवति। पर्णशालाम् इति द्वितीया भवति, कर्मणि द्वितीया। प्रयतः नियतः परिग्रहः पत्नी द्वितीयः यस्य, तद् बहुव्रीहि समस्तपदं वर्तते, दिलीपस्य कृति इति अस्ति इति चिन्तयन्तु। सः तथोक्तः कुशानां शयने, कुशशयने संविष्टः, संविष्टः सुप्तः सन्, वेयर ही स्लेप्ट ऑन कुशग्रास। तस्य वशिष्ठस्य शिष्यानां मध्ययनेन ओके शिष्यानाम् अध्ययनेन वेदपाठेन निवेदितम् अवसानं यस्याः तादृशीं निशां निनाय। So by what is the meaning? English meaning is the close of which was announced by the sage's disciples. Okay, this is the meaning of tachishya adhyayana nivedita avasanam nisham ninaya. Nisham ninaya means he understood that my this night has passed. अपररात्रेः अध्ययने मनुः वदति निशान्तेन परिश्रान्तः ब्रह्मादित्यः पुनः स्वपेत् इति। निशायाः अन्ते परिश्रान्तः ब्रह्मादित्यः न पुनः स्वपेत्, मीनिंग इज इन ब्राह्म मुहूर्त, if that is a Veda अध्ययन काल, no one should sleep at that period. ब्राह्म मुहूर्ते न स्वपेत इति एकः अर्थः। ब्राह्म मुहूर्त में शयन नहीं करना चाहिए, और ब्राह्म मुहूर्त हो और कोई वेदाध्ययन कर रहा हो तो बिल्कुल भी नहीं सोना चाहिए, नहीं तो बहुत बड़ा दोष लगता है, ऐसा बोलते हैं। न च अपर रात्रम आदित्य पुनः स्वपेत, ब्राह्म मुहूर्ते न स्वपेत इति गौतमः अपि वदति। प्रहर्षिणी वृत्तमेतत्, एतत् वृत्तं किं? प्रहर्षिणं। किमर्थं? सर्गान्त बोधयितुम् idam vrittam upayujyate. It indicates that this sarga is closed now. What is the lakshana of praharshini? Mrau, jrau,